श्रीगणेशाम्बिकाभ्यां नमः। अथ श्रीगणपत्यथर्वशीर्षोपनिषत्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तारक्षो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि, सत्यं वच्मि, अवत्वं माम्, अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानूचानमवशिष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवोत्तरात्तात्, अवदक्षिणात्तात्, अवचोर्ध्वात्तात्, अवाधरात्तात्, सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमिष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वम् अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरों। गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपम्। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपम्, नादः सन्धानं, संहिता सन्धिः, सैषा गणेशविद्या, गणकऋषिः, निचृद्गायत्री छन्दः, गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये। नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात्प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चति स वाग्मी भवति। चतुर्थ्यामनश्नन् जपति स विद्यावान् भवति। इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते। स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांशस्तनूभिः व्यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। अथ श्री लक्ष्मीनारायण कवचम्। श्री भैरव उवाच। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मालोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसाम्पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादींश्च किमु वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप् छन्दो देवता च लक्ष्मीनारायणो मतः। रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायण कवचस्य शिवः ऋषिः त्रिष्टुप् छन्दः श्री लक्ष्मीनारायण देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवो वतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्यसौ नेत्रे वताल्लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। आं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्यसौ लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्यसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अङं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैरऋत्यां निरऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायाद् ऐशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्य मूर्ध्वे ब्रह्मावताच्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात्सायं निषादौ नरसिंहकः। शङ्कर्षणोर्धरात्रि व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्यसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 हः हा ह्यसौ ह्यस ह्यसौ वहनेर्वतान् माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीलक्ष्मीनारायणाय नमः। अथ महालक्ष्मी स्तुतिः। आदिलक्ष्मी नमस्तेस्तु परब्रह्मस्वरूपिणि यशो देहि धनं देहि सर्वकामाश्च देहि मे। सन्तानलक्ष्मी नमस्तेस्तु पुत्रपौत्रप्रदायिनि पुत्रान् देहि धनं देहि सर्वकामाश्च देहि मे। विद्यालक्ष्मी नमस्तेस्तु ब्रह्मविद्यास्वरूपिणि विद्यां देहि कलां देहि सर्वकामाश्च देहि मे। धनलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यनाशिनी धनं देहि श्रियं देहि सर्वकामाश्च देहि मे। धान्यलक्ष्मी नमस्तेस्तु सर्वाभरणभूषिते धान्यं देहि धनं देहि सर्वकामाश्च देहि मे। मेधालक्ष्मी नमस्तेस्तु कलिकल्मषनाशिनी प्रज्ञां देहि श्रियं देहि सर्वकामाश्च देहि मे। गजलक्ष्मी नमस्तेस्तु सर्वदेवस्वरूपिणी। अश्वाश्च गोकुलं देहि सर्वकामाश्च देहि मे। धीरलक्ष्मी नमस्तेस्तु पराशक्तिस्वरूपिणी। वीर्यं देहि बलं देहि सर्वकामाश्च देहि मे। जयलक्ष्मी नमस्तेस्तु सर्वकार्यजयप्रदे। जयं देहि शुभं देहि सर्वकामाश्च देहि मे। भाग्यलक्ष्मी नमस्तेस्तु सौमङ्गल्यविवर्धिनी। भाग्यं देहि श्रियं देहि सर्वकामाश्च देहि मे। कीर्तिलक्ष्मी नमस्तेस्तु विष्णुवक्षस्थलस्थिते। कीर्तिं देहि श्रियं देहि सर्वकामाश्च देहि मे। आरोग्यलक्ष्मी नमस्तेस्तु सर्वरोगनिवारणी। आयुर्देहि श्रियं देहि सर्वकामाश्च देहि मे। सिद्धलक्ष्मी नमस्तेस्तु सर्वसिद्धिप्रदायिनी। सिद्धिं देहि श्रियं देहि सर्वकामाश्च देहि मे। सौन्दर्यलक्ष्मी नमस्तेस्तु सर्वालङ्कारशोभिते। रूपं देहि श्रियं देहि सर्वकामाश्च देहि मे। साम्राज्यलक्ष्मी नमस्तेस्तु भुक्तिमुक्तिप्रदायिनी। मोक्षं देहि श्रियं देहि सर्वकामाश्च देहि मे। मङ्गले मङ्गलाधारे माङ्गल्ये मङ्गलप्रदे। मङ्गलार्थं मङ्गलेशि माङ्गल्यं देहि मे सदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। शुभं भवतु कल्याणि आयुरारोग्यसम्पदां। मम शत्रुविनाशाय दीपज्योति नमोऽस्तु ते। दीपज्योति नमस्तेस्तु दीपज्योति नमोऽस्तु। ॐ भद्रं कर्णेभिः शृणुयाम देवाः। भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैस्तुष्टुवांशस्तनूभिः। व्यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धस्रवाः। स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्तारक्षो अरिष्टनेमिः। स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमिष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वम् अवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरों। गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते। सायमधीयानो दिवस्कृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चति स वाग्मी भवति। चतुर्थ्यामनश्नं जपति स विद्यावान् भवति। इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते। महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांशस्तनूभिः व्यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। अथ श्री लक्ष्मीनारायण कवचम्। श्री भैरव उवाच। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादींश्च किं वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवः ऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवो वतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्यसौ नेत्रे वताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नाशां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। आं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्यसौ लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मीविष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मीकैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्यसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अङं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैरऋत्यां निरऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायाद् ऐशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्य मूर्ध्वे ब्रह्मावताच्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सायं निषादौ नरसिंहकः। शङ्कर्षणोर्धरात्रि व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्यसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 हः हा ह्यसौ ह्यस ह्यसौ वहनेर्वतान्माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्र। पुत्राश्चिरायुषः। गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवि कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं। गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीलक्ष्मीनारायणाय नमः। अथ महालक्ष्मी स्तुतिः। आदिलक्ष्मी नमस्तेस्तु परब्रह्मस्वरूपिणि यशो देहि धनं देहि सर्वकामाश्च देहि मे। सन्तानलक्ष्मी नमस्तेस्तु पुत्रपौत्रप्रदायिनि पुत्रान् देहि धनं देहि सर्वकामाश्च देहि मे। विद्यालक्ष्मी नमस्तेस्तु ब्रह्मविद्यास्वरूपिणि विद्यां देहि कलां देहि सर्वकामाश्च देहि मे। धनलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यनाशिनी धनं देहि श्रियं देहि सर्वकामाश्च देहि मे। धान्यलक्ष्मी नमस्तेस्तु सर्वाभरणभूषिते धान्यं देहि धनं देहि सर्वकामाश्च देहि मे। मेधालक्ष्मी नमस्तेस्तु कलिकल्मषनाशिनी प्रज्ञां देहि श्रियं देहि सर्वकामाश्च देहि मे। गजलक्ष्मी नमस्तेस्तु सर्वदेवस्वरूपिणी अश्वाश्च गोकुलं देहि सर्वकामाश्च देहि मे। धीरलक्ष्मी नमस्तेस्तु पराशक्तिस्वरूपिणी वीर्यं देहि बलं देहि सर्वकामाश्च देहि मे। जयलक्ष्मी नमस्तेस्तु सर्वकार्यजयप्रदे जयं देहि शुभं देहि सर्वकामाश्च देहि मे। भाग्यलक्ष्मी नमस्तेस्तु सौमङ्गल्यविवर्धिनी भाग्यं देहि श्रियं देहि सर्वकामाश्च देहि मे। कीर्तिलक्ष्मी नमस्तेस्तु विष्णुवक्षस्थलस्थिते कीर्तिं देहि श्रियं देहि सर्वकामाश्च देहि मे। आरोग्यलक्ष्मी नमस्तेस्तु सर्वरोगनिवारणी आयुर्देहि श्रियं देहि सर्वकामाश्च देहि मे। सिद्धलक्ष्मी नमस्तेस्तु सर्वसिद्धिप्रदायिनी सिद्धिं देहि श्रियं देहि सर्वकामाश्च देहि मे। सौन्दर्यलक्ष्मी नमस्तेस्तु सर्वालङ्कारशोभिते रूपं देहि श्रियं देहि सर्वकामाश्च देहि मे। साम्राज्यलक्ष्मी नमस्तेस्तु भुक्तिमुक्तिप्रदायिनी मोक्षं देहि श्रियं देहि सर्वकामाश्च देहि मे। मङ्गले मङ्गलाधारे माङ्गल्ये मङ्गलप्रदे मङ्गलार्थं मङ्गलेशि माङ्गल्यं देहि मे सदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। शुभं भवतु कल्याणी आयुरारोग्यसम्पदां मम शत्रुविनाशाय दीपज्योति नमोऽस्तु ते। दीपज्योति नमस्तेस्तु। दीपज्योति नमोऽस्तु ते। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांशस्तनूभिः व्यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरों गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परं। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात्प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चति स वाग्मी भवति। चतुर्थ्यामनश्नन् जपति स विद्यावान् भवति। इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते। स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांशस्तनूभिः व्यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। अथ श्री लक्ष्मीनारायण कवचम्। श्री भैरव उवाच। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मालोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसाम्पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणादींश्च किमु वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप् छन्दो देवता च लक्ष्मीनारायणो मतः। रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायण कवचस्य शिवः ऋषिः त्रिष्टुप् छन्दः श्री लक्ष्मीनारायण देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्यसौ नेत्रेवताल्लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। आं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्यसौ लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्यसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अङं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैरऋत्यां निरऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायाद् ऐशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्य मूर्ध्वे ब्रह्मावताच्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात्सायं निषादौ नरसिंहकः। शङ्कर्षणोर्धरात्रि व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराज चौररिपुतः पायाच्च मां केशवः। ह्रीं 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 हः हा ह्सौः ह्स ह्सौः वहनेर्वतान् माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीलक्ष्मीनारायणाय नमः। अथ महालक्ष्मी स्तुतिः। आदिलक्ष्मी नमस्तेस्तु परब्रह्मस्वरूपिणि यशो देहि धनं देहि सर्वकामाश्च देहि मे। सन्तानलक्ष्मी नमस्तेस्तु पुत्रपौत्रप्रदायिनि पुत्रान् देहि धनं देहि सर्वकामाश्च देहि मे। विद्यालक्ष्मी नमस्तेस्तु ब्रह्मविद्यास्वरूपिणि विद्यां देहि कलां देहि सर्वकामाश्च देहि मे। धनलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यनाशिनी धनं देहि श्रियं देहि सर्वकामाश्च देहि मे। धान्यलक्ष्मी नमस्तेस्तु सर्वाभरणभूषिते धान्यं देहि धनं देहि सर्वकामाश्च देहि मे। मेधालक्ष्मी नमस्तेस्तु कलिकल्मषनाशिनी प्रज्ञां देहि श्रियं देहि सर्वकामाश्च देहि मे। गजलक्ष्मी नमस्तेस्तु सर्वदेवस्वरूपिणी अश्वाश्च गोकुलं देहि सर्वकामाश्च देहि मे। धीरलक्ष्मी नमस्तेस्तु पराशक्तिस्वरूपिणी वीर्यं देहि बलं देहि सर्वकामाश्च देहि मे। जयलक्ष्मी नमस्तेस्तु सर्वकार्यजयप्रदे जयं देहि शुभं देहि सर्वकामाश्च देहि मे। भाग्यलक्ष्मी नमस्तेस्तु सौमङ्गल्यविवर्धिनी भाग्यं देहि श्रियं देहि सर्वकामाश्च देहि मे। कीर्तिलक्ष्मी नमस्तेस्तु विष्णुवक्षस्थलस्थिते कीर्तिं देहि श्रियं देहि सर्वकामाश्च देहि मे। आरोग्यलक्ष्मी नमस्तेस्तु सर्वरोगनिवारणी आयुर्देहि श्रियं देहि सर्वकामाश्च देहि मे। सिद्धलक्ष्मी नमस्तेस्तु सर्वसिद्धिप्रदायिनी सिद्धिं देहि श्रियं देहि सर्वकामाश्च देहि मे। सौन्दर्यलक्ष्मी नमस्तेस्तु सर्वालङ्कारशोभिते रूपं देहि श्रियं देहि सर्वकामाश्च देहि मे। साम्राज्यलक्ष्मी नमस्तेस्तु भुक्तिमुक्तिप्रदायिनी मोक्षं देहि श्रियं देहि सर्वकामाश्च देहि मे। मङ्गले मङ्गलाधारे माङ्गल्ये मङ्गलप्रदे मङ्गलार्थं मङ्गलेशि माङ्गल्यं देहि मे सदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। शुभं भवतु कल्याणि आयुरारोग्यसम्पदां मम शत्रुविनाशाय दीपज्योति नमोऽस्तु ते। दीपज्योति नमस्तेस्तु दीपज्योति नमोऽस्तु ते।